ॐ श्रीगुरुभ्यो नमः हरिः ॐ अथ धूमावती कवचम् श्रीपार्वत्युवाच धूमावत्यर्चनम् शम्भो श्रुतम् विस्तरतो मया कवचम् श्रोतुमिच्छामि तस्या देववदस्व मे श्रीभैरव उवाच शृणुदेवि परम् गुह्यम् न प्रकाश्यम् कलौ युगे कवचम् त्रिधूमावत्याः शत्रुनिग्रहकारकम् ब्रह्माद्या देवि सततम् यद्वशात् अरिघातिनः योगिनो भव शत्रुघ्ना यस्याध्यानप्रभावतः ॐ अस्य त्रिधूमावती कवचस्य पिप्पलाद ऋषिः अनुष्टुप् छन्दः श्रीधूमावती देवता धूम बीजम् स्वाहा शक्तिः धूमावती कीलकम् सर्वशत्रुहनने सकल दुःख निर्मूलनार्थे सकल दारिद्र्य निर्मूलनार्थे सकल रोगबाधा निर्मूलनार्थे पाठे विनियोगः ॐ धूम बीजम् मे शिरःपातु धूम्ललाटम् तदावतु धूमा नेत्रयुगम् पातु वती कर्णौ तदावतु दीर्घातोदरमध्ये तु नाभिम् मे मलिनाम्बरा शूर्पहस्ता पातु गुह्यम् रोक्षा रक्षतु जाननी मुखम् मे पातु भीमाख्या स्वाहा रक्षतु नासिकाम् सर्वम् विद्यावत् कष्टम् विवर्णा बाहुयुग्मकम् चञ्चला हृदयम् पातु दुष्टा पार्श्वम् सदावतु धूतहस्ता सदा पातु पादौ पातु भयावः प्रवृद्धरो मातु भृशम् कुटिला कुटिले क्षणा क्षुत्पिपासार्दिता देवी भयदा कलहप्रिया सर्वाङ्गम् पातु मे देवी सर्वशत्रुविनाशिनी इति ते कवचम् पुञ्जम् कथितम् भुवि दुर्लभम् न प्रकाश्यम् न प्रकाश्यम् न प्रकाश्यम् कलौ युगे पठनीयम् महादेवी त्रिसन्ध्यम् ध्यानतत्परैः दुष्टाभिचारो देवेशी तद्गात्रम् नैव संस्पृशेत् भैरवी भैरवतम् वादे धूमावती तत्त्वे धूमावती कवचम्।